यच्चाहवासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षम् तत्क्षामये त्वामहमप्रमेयम् यत् च अवहासार्थम् असत्कृतः असि विहार शय्या आसन भोजनीषु एकः अथवा अपि अच्युत तत् समक्षं तत् क्षामये त्वं अहम् अप्रमियम् यच्च वहासार्थमसत्कृतोऽसि यच्चा वहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु भोजनेषु विहारशय्यासन भोजनेषु तत्समक्षम् एकोऽथवाप्यच्युत तत्समक्षम् दक्षामये त्वामहमप्रमेयम् क्षामये त्वामहमप्रमेयम् यत् यच्छा वहासार्थमसत्कृतोऽसि विहारशय्यासन भोजनेषु यच्छा वहासार्थमसत्कृतोऽसि विहारशय्यासन त्वामहमप्रमेयम् ोऽथवाप्यच्छुत तत्समक्षं तक्षामहे त्वामहमप्रमेयं यच्छामहासार्थमसत्कृतोऽसि विहारशैत्यासनभोचनेषु एकोऽथवाप्यच्छुत तत्समक्षं तक्षामहे त्वामहमप्रमेयम् यच्चावहासाधमस्कृत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्ष्यामये त्वामहमप्रमे